ॐ हिरण्यवर्णां हरिणीं सुवर्णरजसां चन्द्रां हिरण्मयीं लक्ष्मीं जाततो मावः तामावः चार्पेतो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विद्यमं गामशं पुषानहम् अश्वपूर्वां रद्मद्यां हस्तिनात् प्रमोदिनीं श्रियं देवीमुप्रिये श्रीमा देवी जुस्तां कां सुष्मितां हिरण्यप्राकाराद्रां दुलन्तीं तप्तां तैपतीं पद्मस्थां पद्मवनां तामिहो प्रियेशं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदरां तां पद्मिनीमीं सनबपत्ये अलक्ष्मीमय नशितां त्वावर्णे आदित्यवर्णे तपसु जातो वनस्पतिवक्षसूलो तस्य फलानि तपसा ददन्तु या अन्तराश्च बाह्य अलक्ष्मीः उपेतु मा दिवसकः किञ्चिन्मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमदीं ददातु मे क्षुप्तिपाशाम्बलां ज्येष्ठां लक्ष्मीं नाश्यामहम् अभूतिव समर्दित सर्वानिनोद्म्यग्रहात् गन्धद्वारां दुरादशां नित्यपुष्टां कशिनीम् ईश्वरीं सर्वभूतानां तामिहो प्रियशं मनस कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनस्य मयि शिह शन्तस कर्दमेन प्रजाभूता मयि सम्भव कर्दम शिवं वासे मे कुले मातरं पद्मालिनीम् आप सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेव मातरं शिवशमकुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां वनमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं ददतमावः आर्द्रां यः कर्णीं यष्टिं सुवर्ण हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं ददतमावः ताम आवह जात्वेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासस्वानविन्द्यं पुष्यानहम् यः शुचिः प्रियतो भूत्वा जुहुयादाजमनहं सूक्तं पञ्चदशं च सिकामः सततं जपेत पद्मानने पद्मविपन्नपत्रे पद्मप्रिये पद्मदलदक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्दस्व पद्मानने पद्मोरु पद्माक्षि पन्थम्भवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि गोदायि धनदायि महाधने धनं मे जुषुतां देवी सर्वकामस्य देहि मे पुत्रं पौत्रं धनं धान्यं हस्ते स्वास्वतरीरथं प्रजानां भविषि माता आयुष्मन्तं कतु मे धनमग्निधनं वायुधनं सूर्योधनं वसुः धन्मिन्द्रो बृहस्पतिवरुणो धन्वश्विना वैनते सोमं पिबतु वत्रः सोमं धनस्य सोमिनं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो न शुमामतिः भवन्ति कृत्पुण्यानां भक्त्या श्रीसुतपजापिनां शशिजनीले सरोजस्ते धवलतरा सुगमाले शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन पूर्तिकरी प्रसिंहं विष्णुपतिं क्षमां देवी माधवी माधवप्रियां लक्ष्मीप्रिय सखी देवी नमामि च्युतवल्लभां महालक्ष्मीद विद्महे विष्णुपचित धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्द कर्दमः सीतश्चिक्लित इति विश्रुतः ऋष्य श्रिय पुत्राश्च श्रीदेवदेवतामतः रणरोगादि दारिद्र्य पापशतमत्यवः भयशोक मनस्तापा नशन्तु मम सर्वदा शिवचोष्यमायुष्यमारोग्यमाविदाक्षो भमानं महिते धनं धानं पशु बहुपुत्रलाभं तत्समधिगमायुः ॐ ऐं श्री महालक्ष्मी नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजसां चन्द्रां हिरण्मयीं लक्ष्मीं जाततो मावः तामावः चार्पेतो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विद्यमं गामशं पुषानहम् अश्वपूर्वां रद्मद्यां हस्तिनात् प्रमोदिनीं श्रियं देवीमुप्रिये श्रीमा देवी जुस्तां कां सुष्मितां हिरण्यप्राकाराद्रां दुलन्तीं तप्तां तैपतीं पद्मस्थां पद्मवनां तामिहो प्रियेशं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदरां तां पद्मिनीमीं सनबपत्ये अलक्ष्मीमय नशितां त्वावर्णे आदित्यवर्णे तपसु जातो वनस्पतिवक्षसूलो तस्य फलानि तपसा ददन्तु या अन्तराश्च बाह्य अलक्ष्मीः उपेतु मा दिवसकः किञ्चिन्मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमदीं ददातु मे क्षुप्तिपाशाम्बलां ज्येष्ठां लक्ष्मीं नाश्यामहम् अभूतिव समर्दित सर्वानिनोद्म्यग्रहात् गन्धद्वारां दुरादशां नित्यपुष्टां कशिनीम् ईश्वरीं सर्वभूतानां तामिहो प्रियशं मनस कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनस्य मयि शिह शन्तस कर्दमेन प्रजाभूता मयि सम्भव कर्दम शिवं वासे मे कुले मातरं पद्मालिनीं
आपसृजन्तु स्निग्धानि चिक्लितवस्मै गृहे नीचदेव मात्रं शिवशमुकुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां वनमालिनीं चन्द्रां हिमनीं लक्ष्मीं दधतमावह आर्द्रां यः कर्णीं यष्टिं सुवर्ण हेममालिनीं सूर्यां हिमनीं लक्ष्मीं दधतमावह ताम आवह जात्वेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासस्वानविन्द्यं पुष्यानहम् यः शुचिः प्रियतो भूत्वा जुहुयादाजमनहं सुक्तं पंचदशं च सिकामः सततं जपेत पद्मानने पद्मविपन्नपत्रे पद्मप्रिये पद्मदलदक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्दस्व पद्मानने पद्मोरु पद्माक्षि पन्थम्भवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि गोदायि धनदायि महाधने धनं मे जुषुतां देवी सर्वकामास्य देहि मे पुत्रं पौत्रं धनं धान्यं हस्ते स्वास्वतरीरथं प्रजानां भविषि माता आयुष्मन्तं कतु मे धनमग्निधनं वायुधनं सूर्योधनं वसुः धन्मिन्द्रो बृहस्पतिवरुणो धनवश्विना वैनतेय सोमं पीबतु वत्रः सोमं धनस्य स्वामिनं ददातु स्वामिनः न क्रोधो न च मात्सर्यं न लोभो न शुमामतिः भवन्ति कृतपुण्यानां भक्त्या श्रीसुतपजापिनां शशिजनीले सरोजस्ते धवलतरा सुगमालिशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन पूर्तिकरी प्रसिंहां विष्णुपतिं क्षमां देवी माधवी माधवप्रियां लक्ष्मीप्रिय सखी देवी नमामि चितवल्लभां महालक्ष्मीद विद्महे विष्णुपचित धीमहि तन्नो लक्ष्मी प्रचोदयात् आनंद कर्दमः सीतश्चिक्लित इति विश्रुतः ऋष्य श्रिय पुत्राश्च श्रीदेवदेवतामतः रणरोगादि दारिद्र्य पापशतमत्यवः भयशोक मनस्तापा नशन्तु मम सर्वदा शिवचोष्यमायुष्यमारोग्यमाविदाक्षो भमानं महिते धनं धानं पशु बहुपुत्रलाभं तत्समधिगमायुः ओम ऐं श्री महालक्ष्मी नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजसां चन्द्रां हिमनीं लक्ष्मीं जाततो मावह तामावह चात्वेतो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्द्यमं गामक्षं पुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथ प्रमोदिनीं श्रियं देवीं प्रिये श्रीमा देवी जुस्तां कां सुष्मितां हिरण्यप्राकाराद्रां ज्वलन्तीं तप्तां तैपतीं पद्मस्थां पद्मवनां तामिहो प्रियश्यं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदरां तां पद्मिनीमीं सनबपत्ये अलक्ष्मीमे नशितां त्वावर्णे आदित्यवर्णे तपसु जातो वनस्पतिवक्षशूलो तस्य फलानि तपसा ददन्तु या अन्तराश्च बाह्य अलक्ष्मीः उपेतु मा दिवसकः किञ्चिन्मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमदीं ददातु मे क्षुप्तिपाशाम्बलां ज्येष्ठां लक्ष्मीं नाश्यामहम् अभूतिव समृद्धित सर्वाणि नोद्मे गृहात् गन्धद्वारां दुरादशां नित्यपुष्टां कशिनीं ईश्वरीं सर्वभूतानां तामिहो प्रियश्यं मनसः कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनस्य मयि शिह शन्तस कर्दमेन प्रजाभूता मयि सम्भव कर्दं शिवं वासे मे कुले मातरं पद्मालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस्मै गृहे नीचदेव मात्रं शिवशमुकुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां वनमालिनीं चन्द्रां हिमनीं लक्ष्मीं दधतमावह आर्द्रां यः कर्णीं यष्टिं सुवर्ण हेममालिनीं सूर्यां हिमनीं लक्ष्मीं दधतमावह ताम आवह जात्वेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासस्वानविन्द्यं पुष्यानहम् यः शुचिः प्रियतो भूत्वा जुहुयादाजमनहं सुक्तं पंचदशं च सिकामः सततं जपेत पद्मानने पद्मविपन्नपत्रे पद्मप्रिये पद्मदलदक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्दस्व पद्मानने पद्मोरु पद्माक्षि पन्थम्भवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि गोदायि धनदायि महाधने धनं मे जुषुतां देवी सर्वकामास्य देहि मे पुत्रं पौत्रं धनं धान्यं हस्ते स्वास्वतरीरथं प्रजानां भविषि माता आयुष्मन्तं कतु मे धनमग्निधनं वायुधनं सूर्योधनं वसुः धन्मिन्द्रो बृहस्पतिवरुणो धनवश्विना वैनतेय सोमं पीबतु वत्रः सोमं धनस्य स्वामिनं ददातु स्वामिनः न क्रोधो न च मात्सर्यं न लोभो न शुमामतिः भवन्ति कृतपुण्यानां भक्त्या श्रीसुतपजापिनां शशिजनीले सरोजस्ते धवलतरा सुगमालिशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन पूर्तिकरी प्रसिंहां
विष्णुपतिं क्षमां देवी माधवी माधवप्रियां लक्ष्मीप्रियसखी देवी नमामि चित्वल्लभां महालक्ष्मीद विद्महे विष्णुपतित धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकर्दमः सीतश्चिक्लित् इति विश्रुतः ऋष्य श्रिय पुत्राश्च श्रीदेवदेवतामतः रणरोगादि दारिद्र्य पापशुतमत्यवः भयशोक मनस्तापा नशन्तु मम सर्वदा शिवचोष्यमायुष्यमारोग्यमाविताक्षो भमानं महिते धनं धानं पशु बहुपुत्रलाभं तत्समधिगमायुः। ओम ऐं श्री महालक्ष्मी नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजसां चन्द्रां हिरण्मयीं लक्ष्मीं जाततो मावह तामावह चार्पयतो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विद्यमं गामक्षं पुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथ प्रमोदिनीं श्रियं देवीमुप्रिये श्रीमा देवी जुस्तां कां सुष्मितां हिरण्यप्राकाराद्रां ज्वलन्तीं तप्तां तैपतीं पद्मस्थां पद्मवनां तामिहो प्रियेश्यं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदरां तां पद्मिनीमीं सनपपत्ये अलक्ष्मीमय नशितां त्वावर्णे आदित्यवर्णे तपसु जातो वनस्पतिवक्षसूलो तस्य फलानि तपसा ददन्तु या अन्तराश्च बाह्य अलक्ष्मीः उपेतु मा दिवसकः किञ्चिन्मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमदीं ददातु मे क्षुप्तिपाशाम्बलां ज्येष्ठां लक्ष्मीं नाश्यामहम् अभूतिव समृद्धित सर्वानिनोद्मे गृहात् गन्धद्वारां दुरादशां नित्यपुष्टां कशिनीम् ईश्वरीं सर्वभूतानां तामिहो प्रियश्यं मनस कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनस्य मयि शिह शन्तस कर्दमेन प्रजाभूता मयि सम्भव कर्दम शिवं वासे मे कुले मातरं पद्मालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेव मातरं शिवशमकुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पनमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं ददतमावह आर्द्रां यः कर्णीं यष्टिं सुवर्ण हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं ददतमावह ताम आवह जात्वेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासस्वानविन्द्यं पुष्यानहम् यः शुचिः प्रियतो भूत्वा जुहुयादाजमनहं सूक्तं पंचदशं च सिकामः सततं जपेत पद्मानने पद्मविपन्नपत्रे पद्मप्रिये पद्मदलदक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्दस्व पद्मानने पद्मोरु पद्माक्षि पन्थम्भवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि गोदायि धनदायि महाधने धनं मे जुषुतां देवी सर्वकामस्य देहि मे पुत्रं पौत्रं धनं धान्यं हस्ते स्वास्वतरीरथं प्रजानां भविष्यमाता आयुष्मन्तं कतु मे धनमग्निधनं वायुधनं सूर्योधनं वसुः धन्मिन्द्रो बृहस्पतिवरुणो धन्वश्विना वैनतेय सोमं पीबतु वत्रः सोमं धनस्य सोमिनं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो नाशुमामतिः भवन्ति कृतपुण्यानां भक्त्या श्रीसुतपजापिनां शशिजनीले सरोजस्ते धवलतरा सुगमाले शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन पूर्तिकरी प्रसिंहां विष्णुपतिं क्षमां देवी माधवी माधवप्रियां लक्ष्मीप्रियसखी देवी नमामि चित्वल्लभां महालक्ष्मीद विद्महे विष्णुपतित धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकर्दमः सीतश्चिक्लित् इति विश्रुतः ऋष्य श्रिय पुत्राश्च श्रीदेवदेवतामतः रणरोगादि दारिद्र्य पापशुतमत्यवः भयशोक मनस्तापा नशन्तु मम सर्वदा शिवचोष्यमायुष्यमारोग्यमाविताक्षो भमानं महिते धनं धानं पशु बहुपुत्रलाभं तत्समधिगमायुः। ओम ऐं श्री महालक्ष्मी नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजसां चन्द्रां हिरण्मयीं लक्ष्मीं जाततो मावह तामावह चार्पयतो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विद्यमं गामक्षं पुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथ प्रमोदिनीं श्रियं देवीमुप्रिये श्रीमा देवी जुस्तां कां सुष्मितां हिरण्यप्राकाराद्रां ज्वलन्तीं तप्तां तैपतीं पद्मस्थां पद्मवनां तामिहो प्रियेश्यं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदरां तां पद्मिनीमीं सनपपत्ये अलक्ष्मीमय नशितां त्वावर्णे आदित्यवर्णे तपसु जातो वनस्पतिवक्षसूलो तस्य फलानि तपसा ददन्तु या अन्तराश्च बाह्य अलक्ष्मीः उपेतु मा दिवसकः किञ्चिन्मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमदीं ददातु मे क्षुप्तिपाशाम्बलां ज्येष्ठां लक्ष्मीं नाश्यामहम्
अभूती व समृद्धीचे सर्वांनी नोद्मेग्रहात गंधद्वारां दुरादशां नित्यपुष्टां कशिनीं ईश्वरीं सर्वभूतानां तामिहो प्रियश्यं मनस कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनस्य मयि शिह शन्तस कर्दमेन प्रजाभूता मयि संभव कर्दम शिवं वासे मे कुले मातरं पद्मालिनीं आप सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेव मातरं शिवशमकुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पनमालिनीं चन्द्रां हिनमीं लक्ष्मीं दधतमावह आर्द्रां यः कर्णीं यष्टिं सुवर्ण हेममालिनीं सूर्यां हिनमीं लक्ष्मीं दधतमावह ताम आवह जात्वेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासस्वानविन्द्यं पुष्यानहं यः शुचिः प्रियतो भूत्वा जुहुयादाजमनहं सुक्तं पंचदशं च सिकामः सततं जपेत पद्मानने पद्मविपनपत्रे पद्मप्रिये पद्मदलदक्षि विश्वप्रिये विष्णुमनोनुकुले त्वत्पादपद्मं मयि सन्दस्व पद्मानने पद्मोरु पद्माक्षि पन्थम्भवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि गोदायि धनदायि महाधने धनं मे जुषुतां देवी सर्वकामास्य देहि मे पुत्रं पौत्रं धनं धान्यं हस्ते स्वास्वतरीरथं प्रजानां भविषि माता आयुष्मन्तं कतु मे धनमग्निधनं वायुधनं सूर्योधनं वसुः धन्मिन्द्रो बृहस्पतिवरुणो धनवश्विना वैनतेय सोमं पिबतु वत्रः सोमं धनस्य स्वामिनं ददातु स्वामिनः न क्रोधो न च मात्सर्यं न लोभो नाशुमामतिः भवन्ति कृतपुण्यानां भक्त्या श्रीसुतपजापिनां शशिजनीले सरोजस्ते धवलतरा सुगमालिशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन पूर्तिकरी प्रसिंहं विष्णुपतिं क्षमां देवी माधवी माधवप्रियां लक्ष्मीप्रिय सखी देवी नमामि च्युतवल्लभां महालक्ष्मीद विद्महे विष्णुपचे धीमहि तन्नो लक्ष्मी प्रचोदयात् आनंद कर्दमः सीतश्चिक्लित इति विश्रुतः ऋष्य श्रिय पुत्राश्च श्रीदेवदेवतामतः रणरोगादि दारिद्र्य पापशतमत्यवः भयशोक मनस्तापा नशन्तु मम सर्वदा शिवचोष्यमायुष्यमारोग्यमाविदाक्षो भमानं महिते धनं धानं पशु बहुपुत्रलाभं तत्समधिगमायुः ओम ऐं श्री महालक्ष्मी नमः। ओम हिरण्यवर्णां हरिणीं सुवर्णरजसां चन्द्रां हिरण्मयीं लक्ष्मीं जाततो मावह तामावह चार्पेतो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विद्यमं गामशं पुषानहम् अश्वपूर्वां मद्मध्यां हस्तिनाथ प्रमोदिनीं श्रियं देवीमुप्रिये श्रीमा देवी जुस्तां कां सुष्मितां हिरण्यप्राकारामाद्रां दुलन्तीं तप्तां तैपतीं पद्मस्थां पद्मवनां तामिहो प्रियश्यं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदरां तां पद्मिनीमीं सनबपत्ये अलक्ष्मीमे नशितां त्वावर्णे आदित्यवर्णे तपसु जातो वनस्पतिवक्षसूलो तस्य फलानि तपसा ददन्तु या अन्तराश्च बाह्य अलक्ष्मीः उपेतु मा दिवसकः किञ्चिन्मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमदीं ददातु मे क्षुप्तिपाशाम्बलां ज्येष्ठां लक्ष्मीं नाश्यामहम् अभूतिव समृद्धीचे सर्वांनी नोद्मेग्रहात गंधद्वारां दुरादशां नित्यपुष्टां कशिनीं ईश्वरीं सर्वभूतानां तामिहो प्रियश्यं मनस कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनस्य मयि शिह शन्तस कर्दमेन प्रजाभूता मयि संभव कर्दम शिवं वासे मे कुले मातरं पद्मालिनीं आप सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेव मातरं शिवशमकुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पनमालिनीं चन्द्रां हिनमीं लक्ष्मीं दधतमावह आर्द्रां यः कर्णीं यष्टिं सुवर्ण हेममालिनीं सूर्यां हिनमीं लक्ष्मीं दधतमावह ताम आवह जात्वेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासस्वानविन्द्यं पुष्यानहं यः शुचिः प्रियतो भूत्वा जुहुयादाजमनहं सुक्तं पंचदशं च सिकामः सततं जपेत पद्मानने पद्मविपनपत्रे पद्मप्रिये पद्मदलदक्षि विश्वप्रिये विष्णुमनोनुकुले त्वत्पादपद्मं मयि सन्दस्व पद्मानने पद्मोरु पद्माक्षि पन्थम्भवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि गोदायि धनदायि महाधने धनं मे जुषुतां देवी सर्वकामास्य देहि मे पुत्रं पौत्रं धनं धान्यं हस्ते स्वास्वतरीरथं प्रजानां भविषि माता आयुष्मन्तं कतु मे धनमग्निधनं वायुधनं सूर्योधनं वसुः धन्मिन्द्रो बृहस्पतिवरुणो धनवश्विना वैनतेय सोमं पिबतु वत्रः
सोमं धनस्य सोमिनं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो नाशुमामतिः भवन्ति कृतपुण्यानां भक्त्या सुतपजापिनां शशिजनीले सरोजस्ते धवलतरा सुगमाले शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन पूर्तिकरी प्रसिंहां विष्णुपतिं क्षमां देवी माधवी माधवप्रियां लक्ष्मीप्रिय सखी देवी नमामि चितवल्लभां महालक्ष्मी विद्महे विष्णुपचे धीमहि तन्नो लक्ष्मी प्रचोदयात् आनंद कर्दमः सीतश्चिक्लित इति विश्रुतः ऋष्य श्रिय पुत्राश्च श्रीदेवदेवतामतः रणरोगादि दारिद्र्य पापशतमत्यवः भयशोक मनस्तापा नशन्तु मम सर्वदा शिवचोष्यमायुष्यमारोग्यमाविदाक्षो भमानं महिते धनं धानं पशु बहुपुत्रलाभं तत्समधिगमायुः ओम ऐं श्री महालक्ष्मी नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजसां चन्द्रां हिरण्मयीं लक्ष्मीं जाततो मावह तामावह चार्पयतो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विद्यमं गामक्षं पुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथ प्रमोदिनीं श्रियं देवीमुप्रिये श्रीमा देवी जुस्तां कां सुष्मितां हिरण्यप्राकारामाद्रां ज्वलन्तीं तप्तां तैपतीं पद्मस्थां पद्मवनां तामिहो प्रियेश्यं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदरां तां पद्मिनीमीं सनबपत्ये अलक्ष्मीमय नशितां त्वावर्णे आदित्यवर्णे तपसु जातो वनस्पतिवक्षसूलो तस्य फलानि तपसा ददन्तु या अन्तराश्च बाह्य अलक्ष्मीः उपेतु मा दिवसकः किञ्चिन्मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमदीं ददातु मे क्षुप्तिपाशाम्बलां ज्येष्ठां लक्ष्मीं नाशामहम् अभूतिव समर्दित सर्वानिनोद्मे गृहात् गन्धद्वारां दुरादशां नित्यपुष्टां कशिनीम् ईश्वरीं सर्वभूतानां तामिहो प्रियश्यं मनसः कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनस्य मयि शिह शन्तस कर्दमेन प्रजाभूता मयि सम्भव कर्दम शिवं वासे मे कुले मातरं पद्मालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेव मातरं शिवशमकुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पनमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं ददतमावह आर्द्रां यः कर्णीं यष्टिं सुवर्ण हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं ददतमावह ताम आवह जात्वेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासस्वानविन्द्यं पुष्यानहम् यः शुचिः प्रियतो भूत्वा जुहुयादाज्यमनहं सुक्तं पञ्चदशं च सिकामः सततं जपेत पद्मानने पद्मविपन्नपत्रे पद्मप्रिये पद्मदलदक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्दस्व पद्मानने पद्मोरु पद्माक्षि पन्थम्भवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि गोदायि धनदायि महाधने धनं मे जुषुतां देवी सर्वकामास्य देहि मे पुत्रं पौत्रं धनं धान्यं हस्ते स्वास्वतरीरथं प्रजानां भविष्यमाता आयुष्मन्तं कतु मे धनमग्निधनं वायुधनं सूर्योधनं वसुः धन्मिन्द्रो बृहस्पतिवरुणो धन्वश्विना वैनतेय सोमं पिबतु वत्रः सोमं धनस्य सोमिनं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो नाशुमामतिः भवन्ति कृतपुण्यानां भक्त्या सुतपजापिनां शशिजनीले सरोजस्ते धवलतरा सुगमाले शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन पूर्तिकरी प्रसिंहां विष्णुपतिं क्षमां देवी माधवी माधवप्रियां लक्ष्मीप्रिय सखी देवी नमामि चितवल्लभां महालक्ष्मी विद्महे विष्णुपचे धीमहि तन्नो लक्ष्मी प्रचोदयात् आनंद कर्दमः सीतश्चिक्लित इति विश्रुतः ऋष्य श्रिय पुत्राश्च श्रीदेवदेवतामतः रणरोगादि दारिद्र्य पापशतमत्यवः भयशोक मनस्तापा नशन्तु मम सर्वदा शिवचोष्यमायुष्यमारोग्यमाविदाक्षो भमानं महिते धनं धानं पशु बहुपुत्रलाभं तत्समधिगमायुः ओम ऐं श्री महालक्ष्मी नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजसां चन्द्रां हिरण्मयीं लक्ष्मीं जाततो मावह तामावह चार्पयतो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विद्यमं गामक्षं पुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथ प्रमोदिनीं श्रियं देवीमुप्रिये श्रीमा देवी जुस्तां कां सुष्मितां हिरण्यप्राकारामाद्रां ज्वलन्तीं तप्तां तैपतीं
पद्मस्थां पद्मवनां तामिहो प्रियेष्यं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदरां तां पद्मिनीमीं सनबपत्ये अलक्ष्मीमय नशितां त्वावर्णे आदित्यवर्णे तपसु जातो वनस्पतिवक्षसूलो तस्य फलानि तपसा ददन्तु या अन्तराश्च बाह्य अलक्ष्मीः उपेतु मा दिवसकः किञ्चिन्मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमदीं ददातु मे क्षुप्तिपाशाम्बलां ज्येष्ठां लक्ष्मीं नाश्यामहम् अभूतिव समर्दित सर्वानिनोद्मेग्रहात् गन्धद्वारां दुरादशां नित्यपुष्टां कशिनीम् ईश्वरीं सर्वभूतानां तामिहो प्रियेष्यं मनसः कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनस्य मयि शिहस्यन्तस कर्दमेन प्रजाभूता मयि सम्भव कर्दम शिवं वासे मे कुले मातरं पद्मालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेव मातरं शिवशमकुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पनमालिनीं चन्द्रां हिमनीं लक्ष्मीं ददतमावः आर्द्रां यः कर्णीं यष्टिं सुवर्ण हेममालिनीं सूर्यां हिमनीं लक्ष्मीं ददतमावः ताम आवह जात्वेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासस्वानविन्द्यं पुष्यानहं यः शुचिः प्रियतो भूत्वा जुहुयादाजमनहं सुक्तं पंचदशं च सिकामः सततं जपेत पद्मानने पद्मविपन्नपत्रे पद्मप्रिये पद्मदलदक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्दस्व पद्मानने पद्मोरु पद्माक्षि पद्मसम्भवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि गोदायि धनदायि महाधने धनं मे जुषुतां देवी सर्वकामास्य देहि मे पुत्रं पौत्रं धनं धान्यं हस्ते स्वास्वतरीरथं प्रजानां भविषि माता आयुष्मन्तं कतु मे धनमग्निधनं वायुधनं सूर्योधनं वसुः धन्मिन्द्रो बृहस्पतिवरुणो धनवश्विना वैनतेय सोमं पिबतु वत्रः सोमं धनस्य स्वामिनं ददातु स्वामिनः न क्रोधो न च मात्सर्यं न लोभो नाशुमामतिः भवन्ति कृतपुण्यानां भक्त्या सुतपजापिनां शशिजनीले सरोजस्ते धवलतरा सुगमालिशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन पूर्तिकरी प्रसिंहं विष्णुपतिं क्षमां देवी माधवी माधवप्रियां लक्ष्मीप्रिय सखी देवी नमामि च्युतवल्लभां महालक्ष्मीद विद्महे विष्णुपचे धीमहि तन्नो लक्ष्मी प्रचोदयात् आनंद कर्दमः सीतश्चिक्लित इति विश्रुतः ऋष्य श्रिय पुत्राश्च श्रीदेवदेवतामतः रणरोगादि दारिद्र्य पापशतमत्यवः भयशोक मनस्तापा नशन्तु मम सर्वदा शिवचोष्यमायुष्यमारोग्यमाविदाक्षो भमानं महिते धनं धानं पशु बहुपुत्रलाभं तत्समधिगमायुः ॐ ऐं श्री महालक्ष्मी नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजसां चन्द्रां हिमनीं लक्ष्मीं जाततो मावह तामावह चात्वेतो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्द्यमं गामशं पुषानहम् अश्वपूर्वां मद्मध्यां हस्तिनाथ प्रमोदिनीं श्रियं देवीं प्रिये श्रीमा देवी जुस्तां कां सुष्मितां हिरण्यप्राकाराद्रां ज्वलन्तीं तप्तां तैपतीं पद्मस्थां पद्मवनां तामिहो प्रियेष्यं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदरां तां पद्मिनीमीं सनबपत्ये अलक्ष्मीमय नशितां त्वावर्णे आदित्यवर्णे तपसु जातो वनस्पतिवक्षसूलो तस्य फलानि तपसा ददन्तु या अन्तराश्च बाह्य अलक्ष्मीः उपेतु मा दिवसकः किञ्चिन्मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमदीं ददातु मे क्षुप्तिपाशाम्बलां ज्येष्ठां लक्ष्मीं नाश्यामहम् अभूतिव समर्दित सर्वानिनोद्मेग्रहात् गन्धद्वारां दुरादशां नित्यपुष्टां कशिनीम् ईश्वरीं सर्वभूतानां तामिहो प्रियेष्यं मनसः कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनस्य मयि शिहस्यन्तस कर्दमेन प्रजाभूता मयि सम्भव कर्दम शिवं वासे मे कुले मातरं पद्मालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेव मातरं शिवशमकुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पनमालिनीं चन्द्रां हिमनीं लक्ष्मीं ददतमावह आर्द्रां यः कर्णीं यष्टिं सुवर्ण हेममालिनीं सूर्यां हिमनीं लक्ष्मीं ददतमावह ताम आवह जात्वेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासस्वानविन्द्यं पुष्यानहं यः शुचिः प्रियतो भूत्वा जुहुयादाजमनहं सुक्तं पंचदशं च सिकामः सततं जपेत
पद्मानने पद्मविपनपत्रे पद्मप्रिये पद्मदलादक्षि विश्वप्रिये विष्णुमनोनुकुले त्वत्पादपद्मं मयि सन्दस्व पद्मानने पद्मोरु पद्माक्षी पन्थम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायि गोदायि धनदायि महाधने धनं मे जुषुतां देवी सर्वकामास्य देहि मे पुत्रं पौत्रं धनं धान्यं हस्ते स्वास्वतरीरथं प्रजानां भविषि माता आयुष्मन्तं कतु मे धनमग्निधनं वायुधनं सूर्योधनं वसुः धन्मिन्द्रो बृहस्पतिवरुणो धनवश्विना वैनतेय सोमं पिबतु वत्रः सोमं धनस्य स्वामिनं ददातु स्वामिनः न क्रोधो न च मात्सर्यं न लोभो न शुमामतिः भवन्ति कृतपुण्यानां भक्त्या सुतपजापिनां शशिजनीले सरोजस्ते धवलतरा सुगमाले शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन पूर्तिकरी प्रसिंहां विष्णुपतिं क्षमां देवी माधवी माधवप्रियां लक्ष्मीप्रिय सखी देवी नमामि चितवल्लभां महालक्ष्मीद विद्महे विष्णुपचित धीमहि तन्नो लक्ष्मी प्रचोदयात् आनंद कर्दमः सीतश्चिक्लित इति विश्रुतः ऋष्य श्रिय पुत्राश्च श्रीदेवदेवतामतः रणरोगादि दारिद्र्य पापशतमत्यवः भयशोक मनस्तापा नशन्तु मम सर्वदा शिवचोष्यमायुष्यमारोग्यमाविदाक्षो भमानं महिते धनं धानं पशु बहुपुत्रलाभं तत्समधिगमायुः ओम ऐं श्री महालक्ष्मी नमः। ओम हिरण्यवर्णां हरिणीं सुवर्णरजसां चन्द्रां हिरण्मयीं लक्ष्मीं जाततो मावह तामावह चार्पेतो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्द्यमं गामक्षं पुषानहम् अश्वपूर्वां रथमद्यां हस्तिनाथ प्रमोदिनीं श्रियं देवीमुप्रिये श्रीमा देवी जुस्तां कां सुष्मितां हिरण्यप्राकाराद्रां ज्वलन्तीं तप्तां तैपतीं पद्मस्थां पद्मवनां तामिहो प्रियेश्यं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदरां तां पद्मिनीमीं सनबपत्ये अलक्ष्मीमय नशितां त्वावर्णे आदित्यवर्णे तपसु जातो वनस्पतिवक्षसूलो तस्य फलानि तपसा ददन्तु या अन्तराश्च बाह्य अलक्ष्मीः उपेतु मा दिवसकः किञ्चिन्मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमदीं ददातु मे क्षुप्तिपाशाम्बलां ज्येष्ठां लक्ष्मीं नाशामहम् अभूतिव समर्दित सर्वानिनोद्मे गृहात् गन्धद्वारां दुरादशां नित्यपुष्टां कशिनीम् ईश्वरीं सर्वभूतानां तामिहो प्रियश्यं मनसः कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनस्य मयि शिह शन्तस कर्दमेन प्रजाभूता मयि सम्भव कर्दं शिवं वासे मे कुले मातरं पद्मालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेव मातरं शिवशमकुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पनमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं ददतमावह आर्द्रां यः कर्णीं यष्टिं सुवर्ण हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं ददतमावह ताम आवह जात्वेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासस्वानविन्द्यं पुष्यानहम् यः शुचिः प्रियतो भूत्वा जुहुयादाज्यमनहं सुक्तं पंचदशं च सिकामः सततं जपेत पद्मानने पद्मविपनपत्रे पद्मप्रिये पद्मदलादक्षि विश्वप्रिये विष्णुमनोनुकुले त्वत्पादपद्मं मयि सन्दस्व पद्मानने पद्मोरु पद्माक्षी पन्थम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायि गोदायि धनदायि महाधने धनं मे जुषुतां देवी सर्वकामास्य देहि मे पुत्रं पौत्रं धनं धान्यं हस्ते स्वास्वतरीरथं प्रजानां भविषि माता आयुष्मन्तं कतु मे धनमग्निधनं वायुधनं सूर्योधनं वसुः धन्मिन्द्रो बृहस्पतिवरुणो धनवश्विना वैनतेय सोमं पिबतु वत्रः सोमं धनस्य स्वामिनं ददातु स्वामिनः न क्रोधो न च मात्सर्यं न लोभो न शुमामतिः भवन्ति कृतपुण्यानां भक्त्या सुतपजापिनां शशिजनीले सरोजस्ते धवलतरा सुगमाले शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन पूर्तिकरी प्रसिंहां विष्णुपतिं क्षमां देवी माधवी माधवप्रियां लक्ष्मीप्रिय सखी देवी नमामि चितवल्लभां महालक्ष्मीद विद्महे विष्णुपचित धीमहि तन्नो लक्ष्मी प्रचोदयात् आनंद कर्दमः सीतश्चिक्लित इति विश्रुतः ऋष्य श्रिय पुत्राश्च श्रीदेवदेवतामतः रणरोगादि दारिद्र्य पापशतमत्यवः भयशोक मनस्तापा नशन्तु मम सर्वदा शिवचोष्यमायुष्यमारोग्यमाविदाक्षो भमानं महिते धनं धानं पशु बहुपुत्रलाभं तत्समधिगमायुः ओम ऐं श्री महालक्ष्मी नमः।
ॐ हिरण्यवर्णां हरिणीं सुवर्णरजसां चन्द्रां हिरण्मयीं लक्ष्मीं जाततो मावह तामावह चार्पेतो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विद्यमं गामक्षं पुषानहम् अश्वपूर्वां रद्मद्यां हस्तिनात् प्रमोदिनीं श्रियं देवीमुप्रिये श्रीमा देवी जुस्तां कां सुष्मितां हिरण्यप्राकाराद्रां दुलन्तीं तप्तां तैपतीं पद्मस्थां पद्मवनां तामिहो प्रियेश्यं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदरां तां पद्मिनीमीं सनबपत्ये अलक्ष्मीमय नशितां त्वावर्णे आदित्यवर्णे तपः जातो वनस्पतिवक्षसूलो तस्य फलानि तपसा ददन्तु या अन्तराश्च बाह्य अलक्ष्मीः उपेतु मा दिवसकः किचिन्मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमदीं ददातु मे क्षुप्तिपासाम्बलां ज्येष्ठां लक्ष्मीं नाश्यामहम् अभूतिव समृद्धित सर्वानिनोद्मेग्रहात् गन्धद्वारां दुरादशां नित्यपुष्टां कशिनीम् ईश्वरीं सर्वभूतानां तामिहो प्रियश्यं मनस कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनस्य मयि शिह शन्तस कर्दमेन प्रजाभूता मयि सम्भव कर्दम शिवं वासे मे कुले मातरं पद्मालिनीम् आप सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेव मातरं शिवशमकुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पनमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं ददतमावह आर्द्रां यः कर्णीं यष्टिं सुवर्ण हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं ददतमावह ताम आवह जात्वेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासस्वानविन्द्यं पुष्यानहम् यः शुचिः प्रियतो भूत्वा जुहुयादाजमनहं सूक्तं पंचदशं च सिकामः सततं जपेत पद्मानने पद्मविपन्नपत्रे पद्मप्रिये पद्मदलदक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्दस्व पद्मानने पद्मोरु पद्माक्षि पन्थम्भवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि गोदायि धनदायि महाधने धनं मे जुषुतां देवी सर्वकामास्य देहि मे पुत्रं पौत्रं धनं धान्यं हस्ते स्वास्वतरीरथं प्रजानां भविषि माता आयुष्मन्तं कतु मे धनमग्निधनं वायुधनं सूर्योधनं वसुः धन्मिन्द्रो बृहस्पतिवरुणो धन्वश्विना वैनते सोमं पिबतु वत्रः सोमं धनस्य स्वामिनं ददातु स्वामिनः न क्रोधो न च मात्सर्यं न लोभो नाशुमामतिः भवन्ति कृतपुण्यानां भक्त्या श्रीसुतपजापिनां शशिजनीले सरोजस्ते धवलतरा सुगमाले शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन पूर्तिकरी प्रसिंहं विष्णुपतिं क्षमां देवी माधवी माधवप्रियां लक्ष्मीप्रिय सखी देवी नमामि च्युतवल्लभां महालक्ष्मीद विद्महे विष्णुपचे धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्द कर्दमः सीतश्चिक्लित इति विश्रुतः ऋष्य श्रिय पुत्राश्च श्रीदेवदेवतामतः रणरोगादि दारिद्र्य पापशतमत्यवः भयशोक मनस्तापा नशन्तु मम सर्वदा शिवचोष्यमायुष्यमारोग्यमाविदाक्षो भमानं महिते धनं धानं पशु बहुपुत्रलाभं तत्समधिगमायुः ॐ ऐं श्री महालक्ष्मी नमः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजसां चन्द्रां हिरण्मयीं लक्ष्मीं जाततो मावह तामावह चार्पेतो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विद्यमं गामक्षं पुषानहम् अश्वपूर्वां रद्मद्यां हस्तिनात् प्रमोदिनीं श्रियं देवीमुप्रिये श्रीमा देवी जुस्तां कां सुष्मितां हिरण्यप्राकाराद्रां दुलन्तीं तप्तां तैपतीं पद्मस्थां पद्मवनां तामिहो प्रियेश्यं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदरां तां पद्मिनीमीं सनबपत्ये अलक्ष्मीमय नशितां त्वावर्णे आदित्यवर्णे तपः जातो वनस्पतिवक्षसूलो तस्य फलानि तपसा ददन्तु या अन्तराश्च बाह्य अलक्ष्मीः उपेतु मा दिवसकः किचिन्मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमदीं ददातु मे क्षुप्तिपासाम्बलां ज्येष्ठां लक्ष्मीं नाश्यामहम् अभूतिव समृद्धित सर्वानिनोद्मेग्रहात् गन्धद्वारां दुरादशां नित्यपुष्टां कशिनीम् ईश्वरीं सर्वभूतानां तामिहो प्रियश्यं मनस कामाकुतिं वाच
सत्यमसीमहि पशूनां रूपमनस्य मयि शिहस्यन्तस कर्दमेन प्रजाभूता मयि संभव कर्दम शिववासे में कुले मातरं पद्मालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेव मातरं शिवशिवकुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां वनमालिनीं चन्द्रां हिमनीं लक्ष्मीं दधतमावह आर्द्रां यः कर्णीं यष्टिं सुवर्ण हेममालिनीं सूर्यां हिमनीं लक्ष्मीं दधतमावह ताम आवह जात्वेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासस्वानविन्द्यं पुष्यानहं यः शुचिः प्रियतो भूत्वा जुहुयादाजमनहं सुक्तं पंचदशं च सिकामः सततं जपेत पद्मानने पद्मविपन्नपत्रे पद्मप्रिये पद्मदलदक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्दस्व पद्मानने पद्मोरु पद्माक्षि पन्थम्भवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि गोदायि धनदायि महाधने धनं मे जुषुतां देवी सर्वकामास्य देहि मे पुत्रं पौत्रं धनं धान्यं हस्ते स्वास्वतरीरथं प्रजानां भविष्य माता आयुष्मन्तं कतु मे धनमग्निधनं वायुधनं सूर्योधनं वसुः धन्मिन्द्रो बृहस्पतिवरुणो धनवश्विना वैनतेय सोमं पीबतु वत्रः सोमं धनस्य स्वामिनं ददातु स्वामिनः न क्रोधो न च मात्सर्यं न लोभो नाशुमामतिः भवन्ति कृतपुण्यानां भक्त्या सुतपजापिनां शशिजनीले सरोजस्ते धवलतरा सुगमालिशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन पूर्तिकरी प्रसिंहां विष्णुपतिं क्षमां देवी माधवी माधवप्रियां लक्ष्मीप्रिय सखी देवी नमामि च्युतवल्लभां महालक्ष्मीद विद्महे विष्णुपतित धीमहि तन्नो लक्ष्मी प्रचोदयात् आनंद कर्दमः सीतश्चिक्लित इति विश्रुतः ऋष्य श्रिय पुत्राश्च श्रीदेवदेवतामतः रणरोगादि दारिद्र्य पापशतमत्यवः भयशोक मनस्तापा नशन्तु मम सर्वदा शिवचोष्यमायुष्यमारोग्यमाविदाक्षो भमानं महिते धनं धानं पशु बहुपुत्रलाभं तत्समधिगमायुः। ओम ऐं श्री महालक्ष्मी नमः।